पुंडरीकाक्षः। तिलाचमनम् आचमन करेंगे। ओम केशवाय नमः, माधवाय नमः, नारायणाय नमः। हस्तौ प्रक्षाल्य ऋषिकेशाय नमः। पवित्रे धारणम् पवित्रेऽस्तु वैष्णवो सवितुर्वः वृषभौ नाम चित्रेण पवित्रेण सूर्यरश्मिभिः तस्य ते पवित्रपते पवित्रभूत सत्कामः। पुणे तक्षके अम्मा पवित्रे धारणं मांगलिक तिलकम यजमानस्य फाले तिलकम तिलक लगाइए यजमान को। ओम त्रायुपं जमदग्नेः कस्य मायदेवे पोत्रायुपं तन्नो अस्तु त्रायुपं मां शिखाबन्धनो। ओम मानस्तोकेतने माने आयुष्मानो भूतमानो अस्वे शरीरिकः मानो वेदान्तभाविनो वदन्तः शतमित्वा हवामहे। शिखाबन्धनं प्राणायाम्यः। ओम भूः ओम भुवः ओम सः ओम मः ओम जनः तपः सत्यं दशपितुर्वरेण्यम् आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरो। हस्तो प्रक्षाल्यः आसनशुद्धिः आसनशुद्धिः। ओम पृथिवीतया कृता देवी तं कृष्णाय त्वं तं च धारे मां देवी पवित्रं कुरु चासनं। कर्मपात्र पूजनं लोटे के जल को दायां हाथ नीचे बाएं पर करके रखना। बम वरुणाय नमः, बम वरुणाय नमः, बम वरुणाय नमः। जलगंधाक्षत पुष्पाणि समर्पयामि। हल्दी एक जल पुष्प डाल देना है। पुष्प उसी पुष्प से अपने ऊपर और सारी सामग्री को शुद्ध करना है। ओम अपवित्रः पवित्रो वा सर्वावस्थांगतो विवाह यास्मरे पुंडरीकाक्षं सबाह्याभ्यन्तरा शुचि पुंडरीकाक्षा पुनातो पुनात पुंडरीकाक्षः। अथ अखण्डदीपमेव ध्यानम्। ओम चंद्रमा मनसो जात चक्षुः सूर्यो अजायत श्रोता त्वायुषप्राणसमुखा गर्गी न जायतः। दीपस्थ धर्मराजाय नमः। ध्यायेध्यानम् अक्षतपुष्पाणि समर्पयामि। पुनः वाम हस्तेन पीली सरसों, बाएं हाथ में पीला सरसों लेना है, दाएं हाथ से उसको ढक लेना है। ओम अब सर्वन्तु ये भूता भूमि संसिता, ये भूता भूमि संस्था, ये भूता विघ्नकर्तारो नश्यन्तु शिवाज्ञः। प्रवन्त भूतानि पिशाचः सर्वतो दिशं सर्वेषां विरोधेन पूजा कर्म शुभारभिः। दो दाना पूर्व दिशा में छोड़ना है। पूर्वे रक्षद्वाराः आग्नेया गरुणध्वजा दक्षिणे पद्मनाभस्तु नैऋत्यं मधुसूदनाम्। दसों दिशा में छोड़ते जाइएगा। पूर्व में, आग्नेय कोण में, दक्षिण में। पूर्वे रक्षद्वाराः आग्नेया गरुणध्वजा दक्षिणे पद्मनाभस्तु नैऋत्यं मधुसूदना। पश्चिमे चैव गोविन्दो वायव्यो तु जनार्दना। उत्तरे श्रीपतेर्रक्षे ईशान्यं तु महेश्वरा। ऊर्ध्वं रक्षतु मेधाता ईशान्यं सुरतः। सब छोड़ देना है। हस्ते च पुष्पाणि गृहीत्वा अथ स्वस्ति वाचनं। हरिः ओम मा ओमानो भद्राः कृतवो यन्तु विश्वतो द्विपदाशो अपरीताश उद्भिदः देवानो यथा सदवृद्धि अशुन्नप्रायो रक्षितारो दिवे दिवे। देवानां भद्रा सुमतृजूयतां मा देवानागुं निवृततां मा देवानागुं सख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्त जीवसे। तं पूर्वया निविदा होमहे वयं भगं मित्रमदितिं दक्षमस्तिधं मा अर्यमणं वरुणपुं सोमाश्विनः सरस्वतीनः सुभगामयस्करद तन्नो पातु मयो भुवातु भेगजं तन्माता पृथिवी तत्पिता द्योः तद्ग्रावाणः सोमसुतो मयो भुवादिष्टानिष्णायुवं तमीशानं जगथुखस्पतिं धियं जिन्वमसे होमहे वयं मा पोखानो यथा वेदसामसवेदे चितार्पायोरुद्धः स्वस्तये। स्वस्ति न इन्द्रो वृद्धस्तवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। बृहदस्वामरुतः वृष्णिमातरः सुभङ्ग्याभानो विदधे तुजग्मयः अग्निर्जिह्वा मनवः सूरचक्षसो विश्वेनो देवा अवसागवन्निहम्। भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्यैमाक्षभृजयतराः स्थिरैरङ्गैस्तुष्टवागुंस्तनूभिर्वसे महि देवहितं यदायुः शतमिन्न शरदो अन्ति देवा यत्रानजकराजर्षन्तनूनां मा पुत्रासो यत पितरो भवन्ति मानो मध्यारीरिगता रुदन्तोः आदित्यद्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना आदित्यजातमदित्यजनित्वं माद्योः शान्तिरन्तरिक्षकं शान्तिः पृथिवी शान्तिरापः शान्तियोखदयः शान्तिः वनस्पतयः शान्ति विश्वे देवाः शान्तिः ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधे यतो यतः शमीहसे ततो नो अपयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देव सवितुर्दुरितानि पराशुभा यद्भद्रां तन्नवाशुभः। ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। गौरी गणेश जी के सामने फूल चावल को अर्पण कर देंगे। चलिए बाएं हाथ में अक्षर ले लेना, दो दो दाना भगवान गौरी गणेश जी के सामने फूल चावल को अर्पण करेंगे। ओम श्रीमन महागणाधिपतये नमः। लक्ष्मी नारायणाभ्याम नमः। उमा महेश्वराभ्याम नमः। वाणी हिरण्यगर्भाभ्याम नमः। सचीपुरंतराभ्याम नमः। मातपितचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। वासुदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सर्वेभ्यो तीर्थेभ्यो नमः। सिद्धबुद्धिसहिताया मंगल मुहूर्ते श्रीमन्महागणाधिपतये नमः। सब छोड़ देना है। पुनः हस्ते एक पुष्पाणि गृहीत्वा अथ मंगल श्लोक पठेय। ॐ सुमुखस्य गगन्तस्य कपिलो गजकर्णका लम्बोदरस्य विकटो विघ्ननाशो विनायका द्रोमकेतुर्गणाध्यक्षो भालचन्द्रो गजाननां द्वादशैतानि नामानि या पठे शृणुयादपि। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटेश्चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नो प्रशान्ते। अभिसिद्धार्थसिद्ध्यर्थं पूजितो या सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमाङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये गौरी नारायणि नमोस्तुते। सर्वदा सर्वकार्येषु नास्ति साममङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनोहरि। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं त्वदेव विद्याबलं देवबलं त्वदेव लक्ष्मीपते ते हृदया स्मरामि। लाभस्तेषां जयस्तेषां प्रतिष्ठेषां पराजया येषामिन्दे हृदयशो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पातुर्धनुर्धरा तत्र सेवयोर्भूतिर्ध्वानीतिर्मतिर्मम। अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृति सकलकल्याणं भाजनं यत्र जायते पुरसन्तमजं नित्यं व्रजामि शरणं हरि। सर्वे स्वारम्भकार्येषु त्रयस्थे भुवनेश्वरा देवादिसन्तना सिद्धिं जनार्दनं विश्वेशं माधवं दण्डेन दण्डपाणिं च भैरवं वन्दे काशे गुहां गङ्गा भवानी मणिकर्णिकां वक्रतुण्ड महाकाया कोटिसूर्यसमप्रभा। निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्मा विष्णु महेश्वरा सरस्वती प्रणम्यादौ सर्वकार्यार्थसिद्धये सिद्धिबुद्धिसहिताय मंगलमूर्तये श्रीमन्महागणाधिपतये नमः। अथ संकल्पः। ॐ विष्णवे नमः। ॐ विष्णवे नमः। ॐ विष्णवे नमः। ॐ विष्णुः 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 श्रीमद्भगवतोः विष्णुराज्ञः प्रवर्तमानस्य ब्राह्मणो द्वितीयप्रारार्धे श्रीश्वेतवाराहकल्पे वैवस्वमन्वन्तरे अष्टाविंशत्तमे कलियुगे कलिप्रथमचरणे जम्बूद्वीपे भरतखण्डे भूलोके आर्यावर्तान्तर्गतेः ब्रह्मवर्तैकदेशेः भारतदेशेः छत्तीसगढमण्डलान्तर्गतेः विलासपुरहाराणा नगरतिभरा ग्रामे देवब्राह्मणानां सन्निधौ विमृशस्राणां मुक्तिः कालयत्नां संवत्सरेः मासानां मासोत्तमे मासेः पुण्यपवित्रमासेः वैशाखमासेः अद्य द्वितीयायां तिथौ सोमवासरानितायां विशिखानक्षत्रः सिद्धयोगाः शुभरास्ते विशिखानक्षत्रः शुभरास्ते शिभास्करेः शुभरास्ते सुदेवगुरु यथाथा स्थाने सेवं ग्रहगुणगण विशेषण विशिष्टायां शुभपुण्यतिथोः गोत्राः पराशरगोत्रोत्पन्नोऽहं श्रीमणिशङ्करशरणः सपत्नीकोऽहं मीनाक्षी नाम्नी देव्यः त्रिपूर्वानाम्निः सपरिवारस्य सपुत्रस्य बान्धवस्य श्रुतिस्मृतिपुराणोक्तपुण्यफलप्राप्त्यर्थं कायिक वाचिक मानसिक सांसार्गिक चतुर्विध पुरुषार्थ प्राप्त लक्ष्मी प्राप्त्यर्थं चिरकाल संरक्षणार्थं मा सर्वविध कल्याण हेतुर्थे विशेषतः पितृमोक्षे श्रीमद्भागवत महापुराण सप्ताह ज्ञान यज्ञ पूर्णाहुति दिवसे मंडपस्य सर्वे आवाहित देवी देवता यथा लब्धो पूजन सामग्री ध्वजाः पूजन कर्ममहं करिष्ये वा कारिष्ये। गणेश जी को चढ़ा दीजिए। ओम जज्जाग्रतो दूरम उदेति देवं तदसुस तथैवैति दूरंगमं ज्योतिकं ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु संकल्प सिद्धिरस्तु। शिव कुशा से अपने ऊपर जल छिड़के। ओम ओम जाग्रतो दूरमुदयति देवं तदसुस तथैवैति दूरंगमं ज्योतिकं ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु संकल्प सिद्धिरस्तु। थोड़ा इसको उधर घुमा दो, इधर उधर घुमा दो सीटी में। ओम चलिए पुनः हाथ न्यास। ओम हृदयाय नमः। ओम अथ न्यास। ओम हृदयाय नमः। ओम शिरसे स्वाहा। ओम शिखाय कवचाय नेत्राय हस्ताय फट। ध्यानो हस्ते अक्षर पुष्पाण गृहीत्वा छोड़ दीजिए, फूल चावल ले लीजिए। भगवान गौरी गणेश जी का ध्यान करेंगे। ओम गणानान्त्वा गणपतिगुं हवामहे प्रियानान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वसो ममयाहं जानि गर्भधमा तुमजा सुलधम्मा। ओम अम्बे अम्बिके अम्बालिके नमानयति कृष्णः सुसुदुकः सुभद्रिकां काम्पेलवासिनिम्मा। ओम भूर्वासा गणेशाम्बिकाभ्यां नमः। ध्याये ध्यानम् अक्षत पुष्पाणि समर्पयामि। पुनः हस्ते अक्षर पुष्पाणि गृहीत्वा अथ वरुण कलश देवता ध्यानम्। ओम तत्त्वायामि ब्राह्मणा वन्दमानस्य शास्त्रे यजमानो भर्विहेडमानो वरुणेह गं समान आयुः प्रमुखेः वरुण कलश देवताभ्यो नमः। ध्याये ध्यानम् अक्षत पुष्पाणि समर्पयामि। पुनः हस्ते अक्षत पुष्पाणि गृहीत्वा अथ खोडस मातृका ध्यानं। गौरी पद्मा सची मेधा सावित्री विजया देवसेना सुधा स्वाहा मातरो लोकमातरा हृदय पुष्टे तथा दृष्टि आत्मना कुलदेवता गणेशेना हृदा होता वृद्धो पूजा सखोडसः श्री खोडस मातृकेभ्यो नमः। खोडस मातृकेभ्यो नमः। ध्याये ध्यानम् अक्षत पुष्पाणि समर्पयामि। सप्तघृत मातृका। ओम श्री लक्ष्मीर्घृतिर्मेधा स्वाहा प्रज्ञा सरस्वती मांगल्ये सुप्रपूज्यन्ते सप्तैता घृत मातरः सप्तघृत मातृकेभ्यो नमः। ध्याये ध्यानम् अक्षत पुष्पाणि समर्पयामि। पुनः हस्ते अक्षत पुष्पाणि गृहीत्वा अथ गजाननाद चतुर्षष्ठयोगिनीः। ओम जयन्ती मंगलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा दाते स्वाहा सदा नमस्तुते। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सर्वमाङ्गलमाङ्गल्ये शिवे सर्वाधिसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमस्तुते। ओम भूर्वासा गजाननाथ चतुर्षष्ठयोगिनीभ्यो नमः। ध्याये ध्यानम् अक्षत पुष्पाणि समर्पयामि। अथ शिक्षात् वास्तुमण्डल देवता ध्यानं। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगप्रधानगम्यं वन्दे विष्णु भवभयहरणं। सर्वलोकैकनाथम्। ॐ अथर्व शिक्षाद् वास्तुमण्डल देवताभ्यो नमः। ध्याये ध्यानम् अक्षतपुष्पाणि समर्पयामि। अथ क्षेत्रपाल मण्डल देवता ध्यानम्। ॐ यं यं अक्षरूपं दशदिशिवदनं भूमिकम्पायमानं संसंहारमूर्तिं श्रीमुकुटजटाशेखरं चन्द्रबिम्बं दं दं दत्तिकायाद्रकाचोद्रहेतं कपालं पं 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 पापनाशं प्रसूतं क्षेत्रपालं नमामि। क्षेत्रपालमण्डलदेवताभ्यो नमः। ध्याये ध्यानम् अक्षतपुष्पाणि समर्पयामि। अथ नवग्रहमण्डलदेवता ध्यानम्। ॐ आकृष्णेन हृदसा वर्तमानो निवेशेन्नं मृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्ति। सूर्यादिनवग्रहमण्डलदेवताभ्यो नमः। ध्याये ध्यानम् अक्षतपुष्पाणि समर्पयामि। पुनः हस्ते अक्षतपुष्पाणि गृहीत्वा अथ प्रधानपीठस्य सर्वतो भद्रमण्डलदेवताः ज्ञानं ध्येयं सदा परिभवानवदिष्टदोहम् तीर्थास्पदं शिवविरञ्चिमुखं शरण्यं प्रेत्वादिहं प्रणतपालभवादिपूतं वन्दे महापुरुषते शरणारविन्दं। ध्याये ध्यानम् अक्षतपुष्पाणि समर्पयामि। नीलाम्बुजश्यामलकोमलाङ्गं सीतासमारोपितवानुभागं पाणो महासायकचारुचापम्। ॐ भूर्वासा पाणो महासायकचारुचापं नमामि रामं रघुवंशनाथं वंशे विभूषितकरानमनीरदावत्पीताम्बरदुर्बिम्बफलादृष्टात् पौडेन सुन्दरमुखादरविन्द्वनेत्रं कृष्णात् परं किमपि तत्त्वमहं न जाने। ॐ भगवते विष्णवे नमः। मण्डपस्य सर्वे आवाहि देवी देवताभ्यो नमः। ध्याये ध्यानम् अक्षतपुष्पाणि समर्पयामि। अथ साम सदाशिव एकादश रुद्रदेवताः ध्यानम्। ॐ नमस्ते रुद्रमन्व उतोतैखवे नमः। बाहुभ्यामुदते नमः। ॐ भूर्वाता श्रीदेवताभ्यो नमः। ध्याये ध्यानम् अक्षतपुष्पाणि समर्पयामि। अथ आञ्जनेय हनुमद्देवता ध्यानम्। इन्द्रध्वजा ध्यानम्। ॐ अतुलितबलिधामं हेमशैलावदेहं धनुजवनकृशानं जानिनामाग्रगण्यं सकलगुणनिधानं वारणानामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। इन्द्रध्वजाय नमः। ध्वजापतकाय नमः। हनुमद्देवताभ्यो नमः। ध्याये ध्यानम् अक्षतपुष्पाणि समर्पयामि। अथ गुरुचरणदेवतानां गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुर्साक्षात् परं ब्रह्मा तस्मै श्रीगुरुवे नमः। श्रीगुरुचरणकमलेभ्यो नमः। ध्याये ध्यानम् अक्षतपुष्पाणि समर्पयामि। अथ एकदन्त्रेण व्यासपीठस्य सर्वे आवाहि देवी देवताः ध्यानम्। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रये विनाशाय श्रीकृष्णाय वयं नमः। यं प्रव्रजन्तमनुपेतुमपेतकृत्वं द्वैपायनो विरहकादर्याजुहावा पुत्रेति तन्मयतया तर्वो विनेदुस्तुं सर्वभूतहृदयं मुनिमानतोऽस्मि। ॐ भूर्वास्वः व्यासाय नमः। सुग्रीवाय नमः। परीक्षित्यै नमः। धन्धकार्यै नमः। सप्तलोकपाल देवताभ्यो नमः। श्रीमद्भागवत महापुराणाय नमः। व्यासपीठस्य व्यासदेवताभ्यो नमः। ध्याये ध्यानम् अक्षतपुष्पाणि समर्पयामि। पाद्योपाद्यं हस्तवर्गं मुखे याचमनीयं सर्वांगे स्नानीयं जलम समर्पयामि। शुद्ध जल से स्नान कराएंगे। कुसा हटा दीजिए। ओम शुद्धबालः सर्वशुद्धबालो मणिबाल शिवाश्विनः श्वेतः श्वेताच्छोर्दाय पशुपतये प्रणायामा अवलिका रुद्रानभो रूपाः पार्जन्याः। शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते पंचामृत स्नानम्। ओम पंचनद्यः सरस्वती पंचामृत से स्नान कराएंगे। ओम पंचनद्यः सरस्वती मपीयन्ति सरस्वती तो पंचधाशो देशे भवत्सरितः पंचामृतं मया नीतं पयोदधिकृतं मधु शर्कराय समायुक्तं स्नानार्थं प्रतिगृह्यतां। पंचामृत स्नानं समर्पयामि। पंचामृत स्नानान्ते शुद्ध जल से स्नान कराएंगे, गंगा जल से स्नान कराएंगे। ओम गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरु। पते ब्रह्माय नमः। मंडप सर्वे आवाहि देवी देवताभ्यो नमः। पंचामृत स्नानान्ते शुद्धोदक स्नानं समर्पयामि। वस्त्रोपवस्त्रं रक्षा सूत्र चढ़ाएंगे। ओम युवा सुवासा परिवीतयागो सुश्रेयान् भवति जायमानः तं धीरः कवचः साध्यो मनसा देवयन्तः। ॐ युवा सुवासः परवीत्यागौ श्रेयान् भवति जायमानः तं धीरः गवचातं धीरसः गवयन्ति साध्यो मनसा देवयन्तः। स्तोपस्तान्ते आचमनीयं जलं समर्पयामि। एकाचमनी जल यज्ञोपवीतं जनेऊ यज्ञोपवीतं परमं पवित्रं प्रजापतेया सहजं दुरस्ता आयुष्यमोग्यं प्रतिमोग्यशोभ्यं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि। गंध चंदनम हल्दी और रोली लगाएंगे। ओम तुम गंधर्वा अखनस्ताम इंदुस्ताम बृहस्पतिः त्वां खधे सोमो राजा विद्वान क्षादमुच्यतः। श्रीखंड चंदनम। वहाँ से दीपक वाली थाली हटाओ, जो काम नहीं हुआ सामने जगह खाली करो। दीपक हटाओ, थाली नीचे कर दो, अगल बगल रख दो। इसमें जानते हैं 3 पीढ़ी का नाम लिखना। आप अपने पिताजी, पिताजी के बाद बब्बा, फिर नाना पक्ष होगा, नाना पर नाना है, नानी पर। अक्षतस्य सुरश्रेषं कुमुक्तस्य शोभितं मया निवेदिता भक्ता गृहाण परमेश्वरः। अक्षतान्ते पुष्पम पुष्पमाला माला पहनाएंगे, पुराना माला उतार दीजिए और नया माला पहना देना है। ओम औषधेः प्रतिमोध्यं प्रशुभतेः प्रशोपरेः अश्वायुषेभ्यः पारिशवः माल्यादीन सुगन्धीनि मालित्यादीन वे प्रभो मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। ओम औषधेः प्रतिमोध्यं प्रशुभतेः प्रशोपरेः अश्वायुषेभ्यः पारिशवः पुष्पं पुष्पमालं समर्पयामि। ए मोना बहन, वो दीपक बनाए हो ना आप? माल्यादीन सुगंधेन मालित्यादीन वे प्रभो मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यतां पुष्पं पुष्पमालाम्। ॐ औषधेः प्रतिमोद्धं प्रशवतेः प्रसोबरेः अश्वा इव सर्दृढः पारइष्ववः। ॐ औषधेः प्रतिमोद्धं प्रशवतेः प्रसोबरेः अश्वा इव सर्दृढः पारइष्ववः। माल्यादीन सुगन्धेन मालित्यादीन वे प्रभो मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यतां पुष्पं पुष्पमालां समर्पयामि। दुर्वा चढ़ाएंगे। ओम कांडात् कांडात् पुरोहन्तिः पुरुषः परस्परि ये वानो दुर्वे प्रणसहस्तेन शतेन च दुर्गं कुमां संहितं मा। ओम कांडात् कांडात् पुरोहन्तिः पुरुषः परस्परि ये वानो दुर्वे प्रणसहस्तेन शतेन च दुर्गं कुमां संहितं मा। बिलपत्ती चढ़ाएंगे। ओम नमो बिल्मिने च कवचने च नमो वर्मणे च वरूथने च नमः सुताय च सुतसेनाय च नमो दुन्धुव्याय च हनन्याय च काशीवासनिवासे च कालभैरवदर्शनो कोटिकन्या महादानं बिल्वपत्रं शिवार्पणं त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुधं त्रिजन्म पापसंहारं बिल्वपत्रं शिवार्पणं बिल्पत्रान्ते समीपत्रम् अमङ्गलानां च समनिं समनिं दुष्कृतस्य दुःखस्वपनाशनं धन्ये समीपत्रां समर्पयामि। समीपत्रान्ते माता जी सिंदूर लगाएंगे। माता गौरी सामने बैठी हैं, उनको सिंदूर लगाएंगे। ओम सिंदूर भे प्रार्थने सुघनासो बात प्रतीयन्तिः घृतस्य धारा अरुखो नवाजी काष्ठा बिंदुर्भिः पिन्नमानः। सिंदूरांते बाबूजी अबीर गुलाल लगाएंगे। अबीरम च गुलालम च शोभा चंदनमेव च अबीरेण अर्चतो देव तः शांतिं प्रयच्छ मे। ओम अहिर्भोगे परियति बाहुजाया हेतिं परिबाधमानः हस्तग्नो विश्वावायुर्द्वान् पुनः गुंसं परिपात विश्वतः। अबीरं गुलालं समर्पयामि। अबीरं गुलालान्ते सुगंधित इत्रं समर्पयामि। सुगंधित इत्रं समर्पयामि। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। सुगंधित इत्रं समर्पयामि। पुष्प ले लीजिए, एक एक पुष्प बीच वाले वेदी में छोड़ना है। यहाँ पे देखिए स्वर्ण वाली मूर्ति है ना, सामने रख लीजिए, हाँ उसी में छोड़ना है। ओम दामोदराय नमः पादौ पूजयामि। ओम माधवाय नमः जघनं पूजयामि। ओम पद्मनाभाय नमः नाभिं पूजयामि। ओम विष्णुमूर्ते नमः उदरं पूजयामि। ओम ज्ञानगम्याय नमः हृदयं पूजयामि। ओम श्रीकंठाय नमः कंठं पूजयामि। सहस्रबाहवे नमः बाहुं पूजयामि। योगिन्यै नमः नेत्रं पूजयामि। उर्गाय नमः ललाटं पूजयामि। नागसुरेश्वराय नमः नासिं पूजयामि। सर्वेश्वराय नमः श्रोत्रं पूजयामि। सर्वप्राण नमः शिखं पूजयामि। सहस्रशीर्षे नमः शिरं पूजयामि। ओम सर्वस्वरूपे नमः सर्वांगं पूजयामि। चलिए माता जी की भी बदली आप ही छोड़ देना है। माता जी हाथ लगाएंगे। ओम फिर से फूल लीजिए। ओम चंपलाय नमः पादौ पूजयामि। ओम चंचलाय नमः। आप माता गौरी जी के ऊपर छोड़ते जाइएगा, ठीक है? आप बाबू जी यहाँ छोड़ेंगे हैं लक्ष्मी जी का। ओम चंपलाय नमः पादौ पूजयामि। ओम चंचलाय नमः जघनं पूजयामि। कुलवासाय नमः कटिं पूजयामि। कात्यायने नमः नाभिं पूजयामि। जठरमात्रे नमः जठरं पूजयामि। विष्णुवल्लभाय नमः वक्षस्थल पूजयामि। कमलवासने नमः हस्तौ पूजयामि। पद्मनाय नमः मुखं पूजयामि। कमलपक्षे नमः नेत्रं पूजयामि। श्रियै नमः शिरं पूजयामि। महालक्ष्म्यै नमः सर्वांगं पूजयामि। आद्यै नमः कमलायै नमः विद्यालक्ष्मी नमः सत्यलक्ष्मी नमः आद्यलक्ष्मी नमः शोभालक्ष्मी नमः भोगलक्ष्मी नमः अमृतलक्ष्मी नमः योगलक्ष्मी नमः। सब छोड़ देना है। धूप बत्ती दिखाएंगे। ओम ब्राह्मणो समुखमासीत् बाहुराजन्यः कृतः ओरोतिर्वैश्यः उद्भांगुं शूद्रो अजायतः। ये वाला पंखा बंद कर दीजिए, थोड़ी देर के लिए पंखा बंद कर दें। धूपम दीपम धूपबत्ती और दीपक दिखाएंगे। ओम बाहुराजन्यः कृतः ओरोतद्वैश्यः बुद्भांगो शूद्रो वजायत वनस्पतिरसोद्भूतो गण्ढाग्रो गण्ढोक्तमः आग्नेया सर्वदेवानां धूपोऽयं मृदगृहीतां धूपमाघ्रापयामि। धूपान्ते प्रत्यक्ष दीपं दर्शयामि। फिर से फेंक दिए नीचे, उठाओ उसको। मना करने के बाद उसी थाली में रखा करो, उसी थाली में रखा करो। इसी तरह आदर करोगे कहीं टेंट वेंट सब जल। हाँ कितना दीपक है जो थाली। चंद्रमा मनसो जात चक्षुः सूर्यो अजायता श्रोता त्वायुः प्राणसमुखा। दङ्कैनजायत वनस्पतिर्सोद्भूतो गण्ठाग्रो गण्ठोत्तमः आग्नेया सर्वदेवानां धूपोऽयं प्रतिगृहीतां मा ॐ धूरसधुर्वधुर्वन्तं धूर्वतं योऽस्मितं धूर्वतितं धूर्वयं वयं धूर्वामः देवानामसवहितमगं ससितमं पपितमं दुष्टतमं देवहूतमं मा ॐ अग्निर्ज्योतिर्अग्निः स्वाहा सूर्यो ज्योतिर्ज्योतिर्सूर्यो स्वाहा अग्निवर्चो ज्योतिर्वर्चः स्वाहा सूर्यो वर्चो ज्योतिर्वर्च स्वाहा ज्योति सूर्यो सूर्यो ज्योति स्वाहा। दीपं दर्शयामि। दीपान्ते जलः हस्तो प्रक्षाल्यः एक पुष्पेण दीपं दर्शयामि। एक पुष्प लेकर के भगवान को दीपक दिखाएंगे। दीपं दर्शयामि। नैवेद्यं गोल गोल घुमा करके भगवान के सामने फूल चढ़ा देंगे। नैवेद्यं ॐ नाभ्या आसीदन्तरिक्षगुं शेष्णो द्योः समवृततां पद्भ्यां भूमृतिसः स्रोतान् तथा लोकान् कल्पयन्। प्राणाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये आचमनीयं प्रत्याचमनीयं शुद्धाचमनीयं जलं समर्पयामि। तुरीयं वस्तु गोविन्दं तुभ्यमेव समर्पये। ग्रहाण सुमुखो भूत्वा प्रसीद परमेश्वरः। प्राणाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये आचमनीयं जलं समर्पयामि। ॐ या फलेन या फला पुष्पायास पुष्पणे बृहस्पतिर्पशुस्थानो मुञ्चन्त गुंहसः ऋतुफलान्ते मुखवासार्थे सफलताम्बूलं मुखे ते ताम्बूलं नयनयुगले काजनकला ललाटे काश्मीरं विलसति गले मौक्तिकर्काम् सुरत्काञ्ची साटे प्रतकटतटे हाटकमयि भजामि स्त्वं गौरी नगपति किशोरी विरतां मुखवासार्थे सफलताम्बूलान्ते द्रव्यदक्षिणाम्। ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पत्रिकया शीर्षदाधार पृथिवीं द्यां देवं कस्मै देवाय विख्या विधेयं द्रव्यदक्षिणान्ते प्रदक्षिणाम्। ओम तीर्थानि प्रजन्त शिखा हस्तानि खङ्गृहातेखाग्निसहस्रयोजने वधन्मानि तन्मसि। ओम तीर्थानि प्रजन्त शिखा हस्तानि खङ्गृहातेखाग्निसहस्रयोजने वधन्मानि तन्मसि। विशेष अर्घ, एक अर्घ बनाएंगे। एक धुनी में हल्दी डालिए, फूल डालिए, चावल डालिए, उसमें पर्याप्त मात्रा में जल डालिए, दुर्वा डाल दीजिए और एक सिक्का डाल देना है। और भगवान सूर्य नारायण भगवान को ध्यान करके हाथ जोड़ करके 3 बार गायत्री जप सूर्य अर्घ सबको देना चाहिए। डेली स्नान करने के बाद सूर्य अर्घ भगवान सूर्य नमस्कार सबको करना चाहिए। ओम एक नीचे पात्र रखिए, दोना एक नीचे रखिए। ओम रक्ष रक्ष गणागच्छ रक्षत्रो लोकरक्षितं भक्तानां भयं कर्ता त्राता भो भवाणमा द्वयं मातृकृपासिन्धो कर्माणि प्रभो वरदस्तं वरं देहि वाञ्छितं वाञ्छितार्थ पूर्णः अनेन सफल अर्घेण सफलोस्तु फलदोस्तु वरदोस्तु सदा मम विशेष अर्घम समर्पयामि। गणेश जी को थोड़ा सा चढ़ाएंगे और सामने धारा देते हुए छोड़ देना है। विशेष अर्घम समर्पयामि। उसी जल को नेत्र में लगा लेना है। ओम। सूर्य अर्घ देने से माइग्रेन की बीमारी दूर होती है। चाहिए। चलिए प्रार्थना करना है, हाथ में फूल चावल लेना है, भगवान से प्रार्थना करना है कि हे प्रभु मैंने पूजन किया, पूजन में कुछ त्रुटि रह गई हो, चित्रनत्र कहीं चला गया हो या कोई सामान में अभाव रह गया हो, उसके लिए हम क्षमा प्रार्थी हैं। विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धिताय नागाननाय सत्यज्ञ विभूषिताय गौरी सुताय गणनाथ नमो नमस्ते। भक्तातिनाशन पराय गणेश्वराय, भक्तातिनाशन पराय गणेश्वराय सर्वेश्वराय सुविधाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्त प्रसन्न वरदाय नमो नमस्ते। नमो नमस्ते स्फटिक प्रभाय सुश्वेतहाराय सुमंगलाय सुपासहस्ताय जशासनाय जलाधिनाथाय नमो नमस्ते। नमस्ते ब्रह्मरूपाय विष्णुरूपाय ते नमः। नमस्ते रुद्ररूपाय करिरूपाय ते नमः। विश्वस्वरूपरूपाय नमस्ते ब्रह्मचारिणे भक्तप्रियाय देवाय नमस्तुभ्यं विनायकं तुं विघ्नसत्त्वदलनेति च सुन्दरेति भक्तप्रदेति सुखदेति फलप्रदेति वृद्ध्याप्रदेति हरये तृतीये सवन्तं तेभ्यो गणेश वरदो भव नित्यमेतां त्वं वैष्णवी शक्तिनरन्तवीर्यं विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतां त्वं वै प्रसन्ना भव मुक्तिहेतु। नमो नमस्ते स्फटिकप्रभाय सुश्वेतहाराय सुमंगलाय सुपासहस्ताय जशासनाय जलाधिनाथाय नमो नमस्ते। ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुः शुक्रा शनि राहु केतवा सर्वे ग्रहा शांतिकरा भवन्तु। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभीष्टादिमुक्ते ददं माधवं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गंगा शुभं शोभते राजते यस्य रामं स्वयं वासदा या सवितं प्रसन्ना नो भाति त्वं सत्यनारायणं विष्णुमीशं भजे। सत्यनारायणं विष्णुमीशं भजे। जय भगवती देवी नमो वरदे जय पाप विनाशिनि बहुफलदे जय शुंभ निशुंभ कपाल हरे प्रणमामि तु देवी नराधि हरे। ओम भूर्भुवः मंडप सर्वे आवाहि देवी देवताभ्यो नमः प्रार्थना पूर्वकं नमस्करोमि। दाहिने हाथ में जल अनेन कृतार्चनेन पूजनेन मंडपस्य आवाहे सर्वेभ्यो देवेभ्यो नमः प्रार्थना पूर्वकं नमस्करोमि। इंद्राय नमः, शुक्राय नमः। जलं समर्पयामि। ओम अनेन कृतार्चनेन पूजनेन मंडप सर्वे आवाहे देवी देवता पूजन प्रियंतां नमः। आसन के नीचे जल। इंद्राय नमः, शुक्राय नमः। ऊपर चल करके व्यासपीठ का पूजन कर देंगे। धुंधकारी सप्तलोकपाल और जो समस्त पितर को विराजमान है उनको सब में थोड़ा सा जल छिड़केंगे, तिलक लगाएंगे। शुभम कहाँ गया? मण्डलस्य सर्वे आवाहि देवी देवता ध्यानम्। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। यं प्रजन्तमनपेतमपेतवृद्धं द्वैपायनो विरहकातरया जुभाव पुत्रेति तन्मयतया तरवो भुवि द्रष्टुं सर्वभूतहृदयं मुनिमानतोऽस्मि। कृष्णाय वासुदेवाय। ऊपर पहुंच जाइए, थोड़ा सा ठाकुर जी का पूजन कर दीजिए, वहाँ भागवत जी उनका पूजन कर दीजिए, दोनों नारियल हैं वहाँ पूजन करना है, चंदन और जल लीजिए। हाँ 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 भर दीजिए, इसमें चले जाओ। वो लड़का कहाँ गया जो यहाँ था, काला काला? ये कह रहा हमारे चाचा जैसे दिखती है, छोटा सा लड़का। तुम्हारे चाचा काले काले हैं क्या? हाँ, तो भी तो काले काले हैं। हाँ, जो एक लड़का नहीं आया है उसको कह रहे। ओम कृष्णाय वासुदेवाय। यहाँ पे दोनों पास है ना, दोनों कार्य शब्द लोकपाल। ओम कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। जय जय श्री राधारमण जय जय नवल किशोर जय गोपी चित चोर प्रभु जय जय माखन चोर। हरि ओम। रचा है सृष्टि जिस प्रभु ने वही सृष्टि चला रहे हैं। जो पेड़ हमने लगाया पहले, जो पेड़ हमने लगाए पहले, उसी का फल अब हम पा रहे हैं। रचा है सृष्टि को जिस प्रभु ने वही सृष्टि चला रहे हैं। इसी धरा से शरीर पाए। आइए कर दिए वो अर्चना हो गई। अब इसके बाद अर्चना होगा, गुरु जी आएंगे अभी तुलसी अर्चना। आज आरती वगैरह लास्ट में होगा। हाँ, पूजन हो गया है, तो बात हो गई गुरु जी। वो बड़े दिया में लंबा बाती रहेगा चारों तरफ। हाँ, चार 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 सब में चार चार दो दो चार मुख का दीपक। हाँ, मतलब एक एक रहेगा ना चारों तरफ ऐसे।